ओम नमो भगवते वासुदेवाय। अथ बृहन्नारदीये पुरुषोत्तममासमाहात्म्ये सुखागमनं नाम प्रथमोऽध्यायः आरभ्यते। श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्रीगोपीजनवल्लभाय नमः। वन्दे वन्दारुमन्दारं वृन्दावनविनोदिनं वृन्दावनकलानाथं पुरुषोत्तममद्भुतं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नैमिषारण्यमाजग्मुर्मुनयः सत्रकाम्यया असितो देवलः पैलः सुमन्तुः पिप्पलायनः सुमतिः काश्यपश्चैव जाबालिर्भृगुरङ्गिराः वामदेवः सुतीक्ष्णश्च शरभङ्गश्च पर्वतः आपस्तम्भोऽथ माण्डव्यो गस्त्यः कात्यायनस्तथा रथितरोरिभुश्चैव कपिलो रैभ्य एव च। गौतमो मुद्गलश्चैव कौशिको गालवक्रतुः अत्रिर्बभ्रुस्त्रितः शक्तिर्बुधो बौधायनो वसुः कौण्डिन्यः पृथुहारीतौ धूम्रः शङ्कुश्च संकृतिः शनिर्विभाण्डकः पङ्को गर्गः काणादेव च। जमदग्निर्भरद्वाजो धूमपो मौनभार्गवः कर्कशः क्षौनकश्चैव शतानन्दो महातपाः विशालाख्यो विष्णुवृद्धो जर्जरो जयजङ्गमौ पारः पाशधरः पूरो महाकायोऽथ जैमिनिः महाग्रीवो महाबाहुर्महोदर महाबलौ उद्दालको महासेन आर्त आमलकप्रियः ऊर्ध्वबाहुरूर्ध्वपाद एकपादश्चतुर्धरः उग्रशीलो जलाशी च पिङ्गलोत्रिर्विभुस्तथा शाण्डीरः करुणः कालः कैवल्यश्च कलाधरः श्वेतबाहुरोमपादः कटुः कालाग्निरुद्रगः श्वेताश्वतर एवाद्यः शरभङ्गः पृथुश्रवाः एते सशिष्या ब्रह्मिष्ठाः वेदाङ्गपारगाः लोकानुग्रहकर्तारः परोपकृतिशालिनः परप्रियरताश्चैव श्रौतस्मार्तपरायणाः नैमिषारण्यमासाद्य सत्रं कर्तुं समुद्यतास् तीर्थयात्रामथोद्दिश्य गेहात् सूतोऽपि निर्गतः पृथिवीं पर्यटन्नेव नैमिषे दृष्टवान् मुनीन् तान् सशिष्यान् नमस्कर्तुं संसारार्णवतारकान् सूतः प्रहर्षितः प्रागाद् यत्रासंस्ते मुनीश्वराः ततः सूतं समायान्तं रक्तवल्कलधारिणम् प्रसन्नवदनं शान्तं परमार्थविशारदम् अशेषगुणसम्पन्नम् अशेषानन्दसम्प्लुतम् ऊर्ध्वपुण्ड्रधरं श्रीमन् नाममुद्राविराजितं शङ्खचक्रधरं दिग्धं गोपीचन्दनमृत्स्नया लसच्छ्रीतुलसीमालं जटामुकुटमण्डितं जपन्तं परमं मन्त्रं हरेः शरणमद्भुतं सर्वशास्त्रार्थसारज्ञं सर्वलोकहिते रतं
जितेन्द्रियं जितक्रोधं जीवन्मुक्तं जगद्गुरुं व्यासप्रसादसम्पन्नं व्यासवद् विगतस्पृहं तं दृष्ट्वा सहसोत्थाय नैमिषेयामहर्षयः। श्रोतुकामाः समाबभ्रुर्विचित्रा विविधा कथाः ततः सूतो विनीतात्मा सर्वान् ऋषिवरान् मुदा बद्धाञ्जलिपुटो भूत्वा ननाम दण्डवन्मुहुः। ऋषय ऊचुः सूत सूत चिरञ्जीव भव भागवतो भवान् अस्माभिस्त्वासनं तेद्य कल्पितं सुमनोहरम् अत्रास्यतां महाभाग श्रान्तोऽसीत्यवदन् द्विजाः। ततस्तु सोपविष्टेषु सर्वेषु च तपस्विषु तपोवृद्धांस्ततः दृष्ट्वा सर्वान् मुनिगणान् मुदा निर्विष्टमासनं भेजे विनयादरौ महर्षणिः। सुखासीनं तदस्तं तु विश्रान्तमुपलक्ष्य च श्रोतुकामाः कथा पुण्या इदं वचनमब्रुवन्। ऋषय ऊचुः सूत सूत महाभाग भाग्यवानसि साम्प्रतं पाराशर्यवचो हार्दं त्वं वेद कृपया गुरु। सुखी कच्चिद् भवानद्य चिरादृष्टः कथं वने श्लाघनीयोऽसि पूज्योऽसि व्यासशिष्यशिरोमणे। संसारेऽस्मिन् सारे तु श्रोतव्यानि सहस्रशः तत्र श्रेयस्करं स्वल्पं सारभूतं च यद्भवेत्। तन्नो वद महाभाग यत्ते मनसि निश्चितं संसारार्णवमग्नानां पारदं शुभदं च यत्। अज्ञानतिमिरान्धानां नेत्रदानपरायण वद शीघ्रं कथासारं भवरोगरसायनं। हरिलीलारसोपेतं परमानन्दकारणम् एवं पृष्टः शौनकाद्यैः सूतः प्रोवाच पाञ्जलिः। सूत उवाच शृण्वन्तु मुनयः सर्वे मदुक्तं सुमनोहरम् आदावहं गतो विप्रास् तीर्थं पुष्करसंज्ञितं स्नात्वा तृप्त्वा ऋषीन् पुण्यान् सुरान् पितृगणानथ ततः प्रयातो यमुनां प्रतिबन्धविनाशिनीं। क्रमादन्यानि तीर्थानि गत्वा गङ्गामुपागतः ततः काशीमुपागम्य गयां गत्वा ततः परम् पितृन्निष्ट्वा ततो वेणीं कृष्णां तदनन्तरं ततः स्नात्वा च गण्डक्यां पुलहाश्रममाव्रजम्। धेनुमत्यामहं स्नात्वा ततः सारस्वते तटे त्रिरात्रमुषितो विप्रास् ततो गोदावरीं गतः। कृतमालां च कावेरीं निर्विन्ध्यां ताम्रपर्णिकां तापीं वैहायसीं नन्दां शर्मदां नर्मदां गतः। गत्वा चर्वणवतीं पश्चात् सेतुबन्धमथागमं ततो नारायणं द्रष्टुं गतोऽहं बदरीवनं। ततो नारायणं दृष्ट्वा तापसानभिवाद्य च नत्वा स्तुत्वा च तं देवं सिद्धक्षेत्रमुपागतः। एवमादिषु तीर्थेषु भ्रमन्नागतवान् कुरून् जाङ्गलं देशमासाद्य हस्तिनापुरगोभवम्। तत्र श्रुतं विष्णुरातो राज्यमुत्सृज्य जग्मिवान्
गंगातीरं महापुण्यं ऋषिभिर्बहुभिर्द्विजाः तत्र सिद्धाः समाजग्मुर्योगिनः सिद्धिभूषणाः देवर्षयश्च तत्रैव निराहाराश्च केचन वाताम्बुपर्णाहाराश्च श्वासाहाराश्च केचन फलाहाराः परे केचित् फेनाहाराश्च केचन वाताम्बुपर्णाहाराश्च श्वासाहाराश्च केचन फलाहाराः परे केचित् फेनाहाराश्च केचन तं समाजं द्रष्टुकामस्तत्राहमगमन्दुजाः तत्र जगाम भगवान् ब्रह्मभूतो महामुनिः व्यासपुत्रो महातेजः शुकदेवः प्रतापवान् श्रीकृष्णचरणाम्भोजे मनसो धारणां दधत् तं दुष्टवर्षं योगेशं कम्बुकण्ठं मदोन्नतं स्निग्धालकावृतमुखं गूढजत्रुं ज्वलत्सभम् अवधूतं ब्रह्मभूतं ष्ठीवद्भिर्बालकैर्वृतं स्त्रीगणैर्धूलिहस्तैश्च मक्षिकाभिर्गजो यथा धूलिधूसरसर्वाङ्गं शुकं दृष्ट्वा महामुनिं मुनयः सहसोत्तस्थुर्बद्धाञ्जलिपुटा मुदा स्त्रियो मूढाश्च बालास्ते तं दृष्ट्वा दूरतः स्थिताः पश्चात्तापसमायुक्ता शुकं नत्वा गृहान् ययुः आसनं कल्पयाञ्चक्रुः शुकायोन्नतमुत्तमम् आसेदुर्मुनयोऽम्भोज कर्णिकायाश्छदा इव तत्रोपविष्टो भगवान् महामुनिर्व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा पूजां दधद्ब्राह्मणकल्पितां तदा रराजताराव्रतचन्द्रमा इव इति श्रीबृहन्नारदीये पुरुषोत्तममासमाहात्म्ये शुकागमनं नाम प्रथमोऽध्यायः। श्रीपुरुषोत्तमार्पणमस्तु।